उवाच शृणुदेवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम् येन मन्त्रप्रभावेण चण्डीजाप शुभो भवेत् नाकवचम् नार्गलास्तोत्रम् कीलकम् न रहस्यकम् न सूक्तम् नापि ध्यानम् च न न्यासो न च वाचनम् कुञ्जिकापाठमात्रेण दुर्गापाठफलम् लभेत् अतिगुह्यतरम् देवि देवानामपि दुर्लभम् गोपनीयम् प्रयत्नेन स्वयोनिरिव पार्वती मारणम् मोहनम् वश्यम् स्तम्भनोच्चाटनादिकम् पाठमात्रेण संसिध्ये कुञ्जिकास्तोत्रमुत्तमम् ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वल हं सं लं छं फट् स्वाहा नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनी नमः कैटवहारिण्यै नमस्ते महिषादिनी नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनि जागतम् हि महादेवी जपम् सिद्धम् कुरुष्व मे ऐङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यम् नमस्ते मन्त्ररूपिणी धां धीं धूं दुर्जटेः पत्नी वां वीं ॐ वागधीश्वरी क्रां ह्रीं ह्रूं कालिका देवी शां श्रीं शूं मे शुभम् कुरु हुं हुं हुङ्काररूपिण्यै जं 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 जम्भनादिनी धां भ्रीं ह्रूं भैरवी भद्रे भवान्यै ते नमो नमः अं कं जं तं तं पं जं शं ह्रीं धूं ऐं ह्रीं हं शं धियाग्रं धियाग्रं त्रोटय त्रोटय दीप्तम् कुरु कुरु स्वाहा पां ह्रीं ॐ पार्वती पूर्णा हां ह्रीं ॐ खेचरी तथा सां श्रीं सूं सप्तशती देव्या मन्त्रसिद्धिम् कुरुष्व मे इदम् तु कुञ्जिकास्तोत्रम् मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यम् कोपितम् रक्ष पार्वती यस्तु कुञ्जिकया देवी हीना सप्तशतीम् पठे न तस्य जायते सिद्धि शरण्ये रोदनम् यथा।